नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। निश्वसितं वेदाः योगेभ्यो किलं जगति कर्ममे तमहं मन्ये विद्यातीर्थमहेश्वरम्। एवम् अर्थज्ञानप्रशंसायाः प्रशंसाबोधिताः मन्त्राः अस्माभिः उच्चार्यमाणाः सन्ति। तत्र अन्यतमो मन्त्रः दृष्टः ये अर्वाङ् उत वा पुराणे वेदं विद्वागुं संहितो वदन्ति इत्याख्यः। ततः प्राक् निरुक्तग्रन्थे प्रमाणान्तरं दृष्टं यदधीतमविज्ञातं निगतेनैव सज्जते अनज्ञायव शुष्कैधो न तज्ज्योतिकर्हिः। एवं स्थाणुरेवं बारहारक्किलाभूत् अधीत्य वेदन्न विजानाति योऽर्थम् इति। तस्य अर्थः चिन्त्यते सम्प्रति। तस्मात् सर्वदेवताबुद्ध्या प्राणिभिः पूज्यस्य वेदार्थविदः लोकद्वयेऽपि श्रेयप्राप्तिरुपपद्यते इति एर्वाङ् इति मन्त्रस्य अन्ते। एवं यस्तु वेदमधीत्यापि अर्थं न विजानाति सोऽयं पुमान् भारमेव हरति। हरति हरणे धारयति इत्यर्थः। तत्र स्थाणुरिति दृष्टान्तः छिन्नशाखं शुष्कं वृक्षमूलं स्थाणुशब्देन उच्यते। छिन्नाः शाखाः यस्य वृक्षस्य एवं शुष्कं यतोहि फलवतः वृक्षस्यापि उपरिवर्धनार्थम् अधस्तनाः शाखाः छिद्यन्ते तथा नास्ति। अस्य शाखाः छिन्नाः किन्तु वृक्षस्य शुष्कः अस्ति। छिन्नशाखं शुष्कं वृक्षमूलं स्थाणुशब्देन उच्यते। तथा यथा इंधनार्थमेव उपयुज्यते न तु पुष्पफलार्थं तथा केवलपाठकस्य भ्रात्यत्वं न भवति इत्येतावदेव न हि अनुष्ठानं स्वर्गादिफलसिद्धिर्वा अस्ति। पाठकाभावे अध्ययन अभावे सति यो दोषः भ्रात्यत्वरूपो दोषः तादृशभ्रात्यत्वम् अस्य न भवति यतोहि अध्ययनं कृतम् इति हेतोः। किन्तु अध्ययनस्य वस्तुतः यत् फलं त्यागाद्यनुष्ठानम् अनुष्ठानेन स्वर्गसिद्धिः तादृशं फलमयं न लभते। यथा शुष्कवृक्षस्य इन्धनार्थमेव उपयोगः पुष्पफलादि फलाद्यर्थम् उपयोगः नास्ति एवम् अयमपि मुख्यं फलं न लभते। यथा इन्धनार्थमेव तादृशः वृक्षः उपयुज्यते न तु पुष्पफलार्थम्। एवं केवलपाठकस्यापि भ्रात्यत्वं न भवति इत्येतावदेव न हि अनुष्ठानं स्वर्गादिफलसिद्धिर्वा अस्ति।
किल इत्यनेन लोकप्रसिद्धिः द्योच्यते। स्थाणुरयं भारहार किलाभूत्। किल इत्यनेन लोकप्रसिद्धिर्द्योच्यते। लोकेऽपि पाठकस्य यावती धनादिपूजा ततोपि अधिका विदुषी दृश्यते। यः वेदपाठं जानाति, पठितुं शक्नोति, तस्य यादृशं धनं प्राप्यते, तेन यादृशं धनं प्राप्यते, ततोपि अधिकं धनम् अर्थज्ञाय दीयते इति। किञ्च यद्वेदवाक्यम् आचार्यात् गृहीतम्, इदं यदधीतम् अभिज्ञातम् इत्यस्य अर्थः। अतः स्थाणुरयं भारहार किलाभूत् अधीत्य वेदं न विजानाति योऽर्थम्, योऽर्थज्ञेत् सकलं भद्रमश्नुते इत्यनेन अर्थज्ञानेन इह औष्ण्योश्च लोके सुखं प्राप्नोति। अर्थज्ञान अभावे भ्रात्यत्व दोषो न भवति, न एतावता स्वर्गादिफलाप्तिः तस्य इत्यतः अध्ययनविधेः अक्षरग्रहणार्थत्वेपि अक्षरग्रहणपर्यन्तत्वेपि उत्तरविधिप्रयुक्तस्य अर्थज्ञानस्य अभावे असम्पादने सोऽपि निन्द्यः एव भविष्यति। यतो निन्द्यः इति चेत् आरब्धं मध्ये त्यक्तम् इति रीत्या भवति। अर्थज्ञानार्थम् अपेक्षितम् अक्षरग्रहणं कृतं, ततोपि प्रयत्नः क्रियते चेत् अर्थज्ञानस्य आप्तिः भवति, किन्तु ततः न क्लेशः भवति इति चित्तवान् मध्यमो भवति। प्रारभ्य विघ्नविहता विरमति मध्याः। यस्तु अर्थज्ञानं सम्पादयति, अर्थज्ञो भवति, स च उभयत्र पूज्यो भवति इति अनर्थज्ञ निन्दा अर्थज्ञस्य प्रशंसा च स्थाणुरयं भारहार किल भवति। एवं यदधीतम् अविज्ञातम् इत्यस्य अर्थः यद्वेदवाक्यम् आचार्यात् गृहीतम्, आचार्यात् गृहीतम् इत्यस्य अर्थः कः? अर्थज्ञानरहितं पाठरूपेणैव पुनः पुनः उच्चार्यते। तत् कदाचिदपि न ज्वलति, स्वार्थं न प्रकाशयति। सम्यक् उच्चार्यते चेदपि अर्थज्ञानं नास्ति इति हेतोः तन्न ज्वलति। सः वेदः स्वार्थं न प्रकाशयति। यथा अग्निरहितप्रदेशे प्रक्षिप्तं शुष्ककाष्ठं न ज्वलति तद्वत्। शुष्कं काष्ठं ज्वलने समर्थं चेदपि अग्निरहितप्रदेशे प्रक्षेपे अस्ति कथं ज्वलति? एवमेव अयं वेदः सम्यक् अधीतः कण्ठस्थे सुस्थितिः, अस्य विनियोगः क्व भवेत्? अर्थज्ञाने उपयोगः भवेत्। यदि अर्थज्ञाने उपयोगः न क्रियते चेत् तन्न ज्वलति। तथा सति तस्य वाक्यस्य वेदत्वमेव मुख्यं न स्यात्। इतोपि अग्रे गच्छति अस्ति, वेदाध्ययनं सम्पन्नमित्येव वक्तुं न शक्यते, यतोहि सः वेदो न स्यात्। कुतो न स्यात्? अलौकिकं पुरुषार्थोपायं वेत्ति अनेन इति वेदशब्दनिर्वचनात्। वेदो नाम कः? पुरुषार्थस्य उपायम् अलौकिकम् उपायं वेत्ति।
येन वेत्ति स एव वेदः येन तु वेदः पठ्यते तदर्थः न चिन्त्यते तेन अधीतस्य वेदत्वमेव न स्यात्। अलौकिकं पुरुषार्थोपायं वेत्ति अनेन इति वेदशब्दनिर्वचनम्। तथा च उक्तं प्रत्यक्षेणानुमित्या वा यस्तूपायो न बुध्यते एतं विदन्ति वेदेन तस्माद् वेदस्य वेदता। यः उपायः प्रत्यक्षतः वा अनुमित्या वा अशक्यः ज्ञातुमशक्यः तादृशः उपायः वेदेन भवति। एतम् उपायं विदन्ति वेदेन तस्मात् वेदस्य वेदता। अतः अर्थज्ञान अभावे ज्ञानजनकत्वं बोधजनकत्वमेव नास्ति वेदस्य। तर्हि अलौकिक उपायजनकत्वं नाम वेदत्वम्। अलौकिक उपायजनकता नास्ति खलु तस्य मन्त्रस्य, तद्दृष्ट्या नास्ति इति हेतोः वेदत्वमेव न स्यात्। अतः मुख्यवेदत्वसिद्धये ज्ञातव्यः एव तदर्थः। वेदपदार्थस्य वेदशब्दस्य रूढ्यङ्गीकारे सर्वोऽपि वेदः तेन ज्ञातः यः वेदः सः मयापि ज्ञातश्चेत् तर्हि सः वेदः भवत्येव खलु। तर्हि कथम् अयं वेदो नास्ति इति चेत् रूढ्यङ्गीकारे भवत्येव वेदत्वम्। किन्तु वित्पत्त्यङ्गीकारे सा वित्पत्तिः यः अनर्थज्ञः तद्विषये न घटते। वित्पत्तिश्च सर्वसम्मता इति हेतोः मुख्यं वेदत्वं मुख्यवेदत्वसिद्धये ज्ञातव्यः एव तदर्थः वेदार्थः। ज्ञातव्यः एव तदर्थः इति न केवलं भाष्यकारेण उच्यते, न किञ्चित् न कयाचित् युक्त्या प्रदर्श्यते दृष्टान्तदाष्टान्तिकेन। वेदः एव साक्षात् वदति वेदार्थो ज्ञेयः इति। स च मन्त्रः यास्केन उदाहृतः निरुक्ते कीदृशः सः मन्त्रः इति। उतत्वः पश्यन्नदादर्शवाच उतत्वः शृण्वन्न शृणोत्येनाम् उतोत्वस्मि तन्वा निसस्रे जाये वपत्या उशती सुवासाः। उतत्वः पश्यन् नददर्श वाचम्। त्वः इति एकपर्यायः सर्वनामसौगिकः त्वशब्दः अस्ति। अदन्तः एकपर्यायः। एकः पश्यन्नपि न पश्यति पश्यन् न ददर्श वाचम् तत्र पूर्वार्धतात्पर्यं स एव दर्शयति। अप्येकः पश्यन् न पश्यति वाचम्। पश्यन् न पश्यति इति कथम् अर्थविरोधः अस्ति खलु। पश्यति भोः किन्तु तस्य दृष्टिः कीदृशविषयिणी अस्ति इति चेत् अयं शब्दः अयं वेदः इत्येतावत् मात्र बोधकः अस्ति इत्येतावत् विषयकमेव ज्ञानं तस्य भवति। न ततोपि विशिष्य अयम् उपसर्गः इदं तिङन्तम् इदं सुबन्त अयं सुबन्तशब्दः ईदृशी विभक्तिः अस्ति इति अर्थज्ञान अभावात् वेदार्थं पश्यति वेदं पश्यन्नपि वेदार्थं न पश्यति इति हेतोः पश्यन्नपि न पश्यति।
अप्येकः शृण्वन् न शृणोत्येनाम् इति अविद्वांसमाह अविद्वांसमाह अर्धच्छम् यः पुमान् अर्थं न वेत्ति तं प्रति पूर्वार्धेन मन्त्रो ब्रूते यः एकः पुरुषः पाठमात्र पर्यवसितः वेदरूपां वाचं पश्यन्नपि न सम्यक् पश्यति कुतः एकवचन बहुवचनादि विवेकाभावे पाठशुद्धेरपि कर्तुम् अशक्यत्वात् इदम् एकवचनम् इदं द्विवचनम् इदं बहुवचनम् इति यः कर्तुं न जानाति एकवचनादि ज्ञानमपि तस्य नास्ति क्वचित् स्खलितता भवति तर्हि पाठशुद्धिमपि सः कर्तुं न शक्नोति एकवचन बहुवचनादि विवेकाभावे पाठशुद्धेरपि कर्तुम् अशक्यत्वात् सा अपेक्षिता भवति तादृशी गतिः बुद्धिरपेक्षिता एकवचनादि बुद्धिः यतः वायुमेव स्वेन भागधे येनोपधावति स एवैनं भूतिं गमयति आदित्यानेव स्वेन भागधे येनोपधावति ते एवैनं भूतिं गमयन्ति इति गमयति गमयन्ति त एवैनं स एवैनं इत्यनयोः वैलक्षण्यं यः अवगच्छति एकवचनादि विशेषज्ञानवान् अवगच्छति तर्हि वायुः इत्येकः कर्ता अस्ति वायुः भूतिं गमयति इत्येकवचनमपेक्षते आदित्यान् इति बहुवचनमस्ति अतः यतोः ते इति बहुवचनमपेक्षते भूतिं गमयन्ति इति बहुवचनमपेक्षते यस्तु एवं न जानाति सम्यक् कंठस्थं करोति तथापि कदाचित् स्खलितवशात् अन्यथा पाठे संपन्ने तमेव पाठम् अनुवर्तयति शोधयितुं न शक्नोति आदित्यानेव स्वेन भागधे येनोपधावति एवैनं भूतिं गमयति इत्यादौ अव्युत्पन्नः कथं पाठं निश्चिनुयात् तत्र एवं पाठः इति कथं निश्चिनुयात् अतः सामान्यतः वा संस्कृतज्ञानम् अत्यन्तम् अपेक्षितं तादृशं ज्ञानं नास्ति चेत् पश्यन्नपि न पश्यति इति भवति सामान्यतः इत्यपेक्षया अङ्गादिज्ञानम् इत्यर्थः तर्हि साङ्गाध्ययनमस्ति चेत् तर्हि तस्य सर्वं सिद्ध्यति वा इति चेत् न तत्रापि इतोपि अस्ति वेदार्थः सामान्यभूतः कीदृशः उदत्वशृण्वन्न शृणोत्येन शिक्षां पठति व्याकरणं पठति निरुक्तं पठति छन्दः पठति अतः पादव्यवस्थां जानाति निरुक्तं पठति अर्थविशेषे तात्पर्यम् अवगच्छति व्याकरणं पठति संध्यादिविशेषं जानाति एकवचनादि ज्ञानं तस्य भवति शिक्षां पठति उच्चारणशैलीं जानाति कल्पसूत्राभ्यां विनियोगं जानाति किन्तु अर्थज्ञानार्थं न एतावदेव पर्याप्तम् अन्यदपि अपेक्षितम् अन्यः कश्चित् अर्थज्ञानाय व्याकरणाद्यङ्गानि शृण्वन्नपि मीमांसाराहित्यात् एनां वेदरूपां वाचं न सम्यक् शृणोति व्याकरणाद्यङ्गं शृण्वन्नपि अङ्गानि शृण्वन्नपि इत्यनेन व्याकरणादिकं श्रुतन्तेन अतः शब्दज्ञानमस्ति अत्यन्तम् अज्ञानी इति नास्ति अयं किन्तु तावतापि तेन व्याकरणादिज्ञानमात्रं न पर्याप्तं ज्ञानेन नालं मीमांसाज्ञानस्य अपेक्षा अस्ति अन्यत् कश्चित् अर्थज्ञानाय व्याकरणाद्यङ्गानि शृण्वन्नपि न शृणोति वेदरूपां वाचं सम्यक् न शृणोति यतः
वेदार्थस्य तात्पर्यं न निश्चेतुं शक्नोति एतावता कुतस्तथा सम्यक् व्याकरणे निष्पन्नः पदिप्रतिपत्तिविभागेन चेत् तर्हि स्वाविदस्य संशयः न भवति अक्षोहागमलघ्वदन्देः प्रयोजनमिति न हि वैयाकरणस्य संशयः उत्पद्य विनश्यति सन्देहः इति संशय प्राग्भावः उच्यते तस्य संशयः एव नोत्पद्यते इत्यतः कुतः अर्थबोधो न जायते इति चेत् शब्दार्थज्ञाने अपि मन्त्रस्य तात्पर्यं क्व इति तु व्याकरणेन नोच्यते पदपदार्थः उच्यते तावदेव वाक्यार्थज्ञानार्थं वाक्यशास्त्रं पठनीयम् इदं तु पदशास्त्रमस्ति वाक्यार्थज्ञानं तु वाक्यशास्त्रात् भवति मीमांसाख्यात् तत्र कश्चन दृष्टान्तः उच्यते यावतः अश्वान् प्रतिगृह्णीयात् तावतः वारुणान् चतुष्कपालान् निरूपेत् इति दक्षिणात्वेन यावतः अश्वान् प्रतिगृह्णीयात् यः स्वीकरोति प्रतिग्रहं करोति तावतः वारुणान् चतुष्कपालान् निरूपेत् तर्हि प्रतिग्रहसम्बन्धी वारुणीष्टिः इति चेत् यः प्रतिगृहीता तेन एव इष्टिः कर्तव्या इति अर्थः अवगच्छेत् अर्थः प्रतीयते अस्मात् वाक्यात् इत्यत्र व्याकरण नात्र प्रतिगृहीतुः उच्यते अनेन वाक्येन धातुः इष्टिः उच्यते निर्वापः वारुणान् चतुष्कपालान् निरूपेत् इति निर्वापनं दात्रा कर्तव्यं न तु प्रतिगृहीत्रा ईदृशः अर्थविशेषः मीमांसा ज्ञानं विना न सम्भवति तात्पर्यग्रहः न भवति इति हेतोः वेदः पठनीयः तदनु शिक्षाद्यङ्गानि पठनीयानि न एतावता तृप्तिः मीमांसा पठनीया तत्र कर्मकाण्डगतमन्त्रार्थबोधनार्थम् पूर्वमीमांसा एवं ब्रह्मकाण्डगतमन्त्रार्थज्ञानार्थम् उत्तरमीमांसाप्यध्येयैव भूषि इत्यतः तत्त्वं शृण्वन् न शृणोत्येनां यः किञ्चित् पठति अङ्गादिकमपि तावता सः समर्थो भवति इति न मीमांसापि अवश्यम् अध्येया अन्यथा तात्पर्यज्ञानं न भवति तस्य किञ्चित् शृणोति तत्त्वं शृण्वन् कञ्चन अर्थम् अवगच्छति किन्तु सः अर्थः तात्पर्यविषयी भूतो वा अथवा मन्त्रस्य अत्रैव अयमेव अर्थः निर्णयो वा युक्तो वा इति चेत् सः तज्ज्ञानं मीमांसया भवति तस्मात् उभयविधमपि अविद्वांसं प्रति एवमाह वेदार्थज्ञानाभावेपि निन्दा मीमांसाज्ञानाभावेपि निन्दा अस्ति तृतीयपादे तु उभयविधज्ञाने सति तस्य स्वयं वेदार्थज्ञानं भवति तृतीयपादतात्पर्यं भवति उतो त्वस्मै तन्वा विसस्रे अपि एकस्मै तन्वं विसस्रे शरीरवाची धनुशब्दः तन्वं विसस्रे स्वम् आत्मानं विवृणुते ज्ञानं प्रकाशनम् अर्थस्य अहानया वाचा नाम अपिशब्दपर्यायः उतो शब्दः पूर्वोक्त अनभिज्ञवैलक्षण्याय अत्र प्रयुक्तः यस्तु पूर्वोक्तः शृण्वन्नपि न शृणोति तदपेक्षया विलक्षणः यः अस्ति तस्मै तु तन्वं विसस्रे यस्तु उभये ज्ञानवान् अस्ति निपातानाम् अनेकार्थत्वात् कुतो इत्यस्य विलक्षणार्थत्वम् यः पुमान् व्याकरणाद्यङ्गैः स्वशब्दार्थं मीमांसया तात्पर्यं बोधयितुं प्रवृत्तः तस्मै एकस्मै तादृशाय वेदः स्वकीयां तनुं विसस्रे
स्वम इत्यादिकं पदव्याख्यानम्। ज्ञानमित्यादिकं तात्पर्यव्याख्यानम्। स्वशब्दार्थं स्वपदार्थं ज्ञानं बोधयति। वेदार्थ प्रकाशन क्षमं सम्यक् ज्ञानम् अनया तृतीय पादया पादरूपया वाचा मंत्रः तो तस्मै तन्वा विशस्तेयस्तु अंगादि सहितं मीमांसा ज्ञानोपेतं वेदं पठति तस्य तु अर्थाविष्कारः स्वतो भवति। तत्र उपमा औपम्यमेवस्ति। उपमा उत्तमया वाचा जायेव पत्य उषति सुवासाः। उपोत्तमया वाचा जायेव पत्ये कामयमाना सुवासाः ऋतुकालेषु सुवासाः कल्याणवासाः कामयमाना ऋतुकालेषु यथा स एनां पश्यति स शृणोति इति अर्थज्ञ प्रशंसा। यथा ऋतुकालेषु अतीतेषु जाया पतिं प्रेणयति स्वाभिप्रायम् आविष्कर्तुं वाञ्छति स्वतस्तत्र प्रवर्तते। एवमेव वेदाख्यः मीमांसा ज्ञानोपेतं प्रति व्याकरणाद्यङ्गाध्येतारं प्रीणयति। तस्मै स्वार्थं सुलभतया बोधयति स्वयं बोधयति। उषति इत्यस्य व्याख्यानं कामयमाना पत्ये उषति जाया इव सुवासाः जाया इव पत्ये उषति सुवासाः जाया इव अयं वेदः तन्वं विसस्रे स्वाभिप्रायम् आविष्करोति। तृतीयपादार्थस्य उपमा उच्यते। उषति इत्यस्य व्याख्यानं कामयमाना यद्यपि अह्नि गृहकृत्यवेलायां मलिनवासाः तथापि संभोगकालेषु कल्याणवासः भवति। किमर्थं कल्याणवासः कामयमाना यथा सपतिः एनां जायां साकल्येन आदरयुक्तः पश्यति किंच तया उक्तमर्थं हितबुद्ध्या शृणोति तथा अयं चतुर्दश विद्यास्थान परिशीलनोपेतः पुरुषः वेदार्थरहस्यं सम्यक् पश्यति वेदोक्तं च धर्म ब्रह्म स्वरूपमर्थं हितबुद्ध्या स्वीकरोति। पत्न्याः वचः यदा श्रूयते यदा सा प्रियं भाषते भर्त्सयति चेत् न श्रूयते तदानीं। तथा ऋतुकालेषु या पत्नी यद् भाषते तत् शृणोति तत्परं तत्र प्रवर्तते हितबुद्ध्या तत् शृणोति पतिः। एवमेव चतुर्दश विद्यास्थानेषु कुशलः यः अस्ति सः वेदोक्तार्थं सम्यक् अवगच्छति। तत्सादृश्यं पतिसादृश्यं ज्ञानवतः जाया सादृश्यं वेदस्य। तथायं चतुर्दश विद्यास्थान परिशीलनोपेतः पुरुषः वेदार्थरहस्यं सम्यक् पश्यति वेदोक्तं च धर्म ब्रह्म रूपमर्थं हितबुद्ध्या स्वीकरोति श्रेयमुक्ता वेदार्थाभिज्ञानस्य प्रशंसेति। इतोपि एकापि अस्ति। पुनरप्यगन्तरमाह यास्कः उदाजहार तस्योत्तरा भूयसे निर्वचनाय। उतत्वं सख्ये स्थिरपीतमाहुर्नैनं हिन्वद्य विवाचीनेषु
अथेन्वाचरति माजयैष वाचं शुश्रुवान् फलामा पुष्पाम् उतत्तः पश्यन् इत्यादिकायाः ऋचः अनन्तरम् एवम् आम्नाता काचिदृक्। अयमर्थः पूर्वोदाहृतायाः उतत्तः पश्यन् इत्यादिकायाः ऋचः अनन्तरमेव आम्नाता काचिदृक्। तस्य पूर्वोक्त मंत्रार्थस्य भूयसे निर्वचनाय संपद्यते। तमर्थं पूर्वोक्त मंत्रस्य अर्थं ऋचं स्पष्टं प्रतिपादयितुं पुनः निर्वचनं कर्तुं संपद्यते। तमर्थम् अतिशयेन प्रतिपादयितुं प्रभवति। कथम्? उदत्वं सख्ये स्थिरपीतमाहुः। स्वशब्दः एकपर्यायः। अपि च एकं चतुर्दश विद्यास्थान कुशलं पुरुषं वेदरूपायाः वाचः सख्ये स्थित्वा स्थैर्येण वेदोक्तार्थामृतपानयुक्तमाहुः। अभिज्ञाः पंडिताः यः चतुर्दश विद्यास्थान कुशलः तमेवमाहुः। स्थिरपीतमाहुः। स्थिरं पीतः। स्थिरपीतः। किं पीतः? स्थिरः पीतः येन सह स्थिरपीतः। तत्र किं पीतम् इति चेत् अमृतं। तच्च कीदृशं? वेदोक्त अर्थरूपम्। वेदोक्तार्थामृतरूपपानयुक्तम् आहुः। स्थैर्येण वेदोक्तार्थामृतपानयुक्तम् आहुः। के पंडिताः अभिज्ञाः कथयन्ति। वाचः सख्ये स्थित्वा नाम वाचः साहाय्येन यस्थित्याज सचिविदं सखायम् इति मन्त्रे नाम इतः प्राक् चिन्तितः सः मन्त्रः सखिवत् पालयति इति सखिवित् इति वेदः। तादृशं सखायं यस्थित्याज तत्याज तस्य वाचि वाग्रूपमङ्गलमपि नास्ति इत्युक्तम्। तद्वत् अत्र सखी शब्देन वेदरूपा वागुच्यते। सख्ये स्थिरपीतमाहुः। वाचः सख्ये वाचः सख्यं प्राप्य तदानुकूल्येन वेदोक्तार्थरूपम् अमृतं यः स्थिरं पिबति तमाहुः यः चतुर्दशविद्यासनेषु कुशलः। सखिविदं सखायमिति मन्त्रे वेदस्य सखित्वम् उदाहृतम्। यद्वा उदत्वं सख्ये इत्यस्यैव अन्यः अर्थः। स्वर्गलोके देवानां सख्ये स्थित्वा अतिशयेन पीतामृतम् आहुः। तत्त्वं सख्ये स्थिरपीतमाहुः। सख्ये कस्य सख्ये? देवानां सख्ये स्थिरः पीतश्च। स्थिरो भूत्वा अमृतपान अमृतः पीतः अनेन पीतामृतम् आहुः। पीतमृतं येन सह पीतामृतः देवानां सख्ये स्थित्वा अतिशयेन पीतामृतम् आहुः। नैनं हिन्वन्त्यभिवाजीनेषु वाचां विनाः ईश्वराः सभासु प्रगल्भाः वा वाजिनाः। वाचः इनाः वाचा विनाः वाजिनाः कुत्वं न कृतम्। कुतो हि वागिनाः इति कुत्वेन प्राप्नोति किन्तु छान्दसत्वात् कुत्वा अभावेन ज्येष्ठमेव कृतं वाजिनाः। तेषु मध्येपि एनं वेदार्थकुशलं चोदयितुं न हिन्वन्ति। नैनं हिन्वन्ति अपि वाजिनेषु। एनं वाजिनेषु चोदयितुं न हिन्वन्ति।
चोदना नाम प्रश्नः। न हिन्वन्ति न प्राप्नुवन्ति न केऽपि प्राप्नुवन्ति यतः तेन सह विवदितुम् असमर्थत्वात्। अतः वाजिनेषु स्थितेषु अपि एनं कश्चिदपि एनं न हिन्वन्ति। वाजिनेषु मध्ये एनं न हिन्वन्ति केऽपि। अधेन्वाचरति मायजैषः। यस्तु पाठमात्रं सम्पादयति न अर्थज्ञानम् अर्थं न पठति पाठमात्रपरः। यस्तु अन्यः पाठमात्रपरः पुष्पफलरहितां वाचं शुश्रुवान् भवति। पूर्वकाण्डोक्तस्य धर्मस्य ज्ञानं पुष्पम्, उत्तरकाण्डोक्तस्य ब्रह्मणः ज्ञानं फलम्। यथा लोके पुष्पं फलस्य उत्पादकम् तथा वेदानुवचनादि धर्मज्ञानम् अनुष्ठानद्वारा फलात्मक ब्रह्मज्ञानेच्छां जनयति। तमेतं वेदानुवचनेन ब्राह्मणाः विविदिषन्ति यज्ञेन दानेन तपसा नाशकेन इति श्रुतेः। यथा च फलं तृप्तिहेतुः तथा ब्रह्मज्ञानं कृतकृत्यत्वहेतुः। यत्पूर्णानन्दैकबोधस्तद्ब्रह्माहमस्मीति कृतकृत्यो भवति इति श्रुते। तादृश पुष्पफलरहित वेदपाठकः सः एष पुमान् अधेन्वा मायया सह चरति। नवप्रसूतिका क्षीरदोग्ध्री गौः प्रीतिहेतुत्वात् धिनोति इति व्युत्पत्त्या धेनुः इति उच्यते। धेनुर्नाम कः? नवप्रसूतिका क्षीरदोग्ध्री क्षीरदानसमर्था। प्रसूत्यनन्तरमेव क्षीरदानसम्भवः इति हेतोः नवप्रसूतिका क्षीरदोग्ध्री गौः प्रीतिहेतुत्वात् धिनोति इति व्युत्पत्त्या प्रीणयति इति हेतोः धिनोति इति व्युत्पत्त्या धेनुः इति उच्यते। पाठमात्रं प्रति वेदरूपा वाक् धर्मज्ञानरूपं क्षीरं न दोग्धि इति हेतोः अनर्थज्ञस्य वेदः अधेनुः भवति। तादृश्या अधेन्वा अयं मायया च। अत एव असौ माया कपटरूपा ऐन्द्रजालिक निर्मित गोसदृश रूपत्वात्। वस्तुतः गोः स्वभावः यः अस्ति क्षीरप्रदत्वम् इति तादृशस्तु अस्याः न स्वभावः। यतः क्षीरप्रदत्वम् अभीष्टवर्षकत्वं नास्ति। तर्हि नायं गौः किन्तु तथापि तया गवा चरति। मायया गवा चरति, मायया अधेन्वा चरति। तया मायया सह चरन् अयं परमपुरुषार्थं न लभते। अतः वेदार्थः यः अस्ति स द्विविधः। कर्मबोधकः एवं ब्रह्मबोधकः। तत्र कर्मबोधकस्य पुष्पसादृश्यं कर्माणि पुष्पसदृशानि कर्मानुष्ठानादिकं। ब्रह्मज्ञानं तु फलसदृशं। वृक्षः पुष्पितः तदनु फलप्रदः भवति इत्यतः फलं प्रति पुष्पस्य हेतुत्वमस्ति। पूर्वकाण्डोक्तस्य धर्मस्य ज्ञानं पुष्पम्, उत्तरकाण्डोक्तस्य ब्रह्मणः ज्ञानं फलम्।
यथा लोके पुष्पं फलस्य उत्पादकं तथा वेदानुवचनादि धर्मज्ञानम् अनुष्ठानद्वारा फलात्मक ब्रह्मज्ञानेच्छां जनयति। ब्रह्मज्ञानेच्छा ब्रह्मज्ञानमिति फलं तत् संपादकं तद् हेतुभूतं वेदानुवचनं तदुक्त अनुष्ठानं च सर्वमपि कस्य भवति यः अर्थज्ञः तस्यैव भवति। तमेतं वेदानुवचनेन ब्राह्मणाः विदधन्ति तादृशं फलं वेदानुवचनेन ब्राह्मणाः विदधन्ति साक्षात् वा नास्ति यज्ञेन दानेन तपसा अनाशकेन इति आदौ यज्ञेन इत्युक्तम्। कर्मकाण्डोक्ताः मन्त्राः पठनीयाः तदर्थः अवगन्तव्यः यज्ञस्य प्राशस्त्यं ज्ञात्वा यज्ञे प्रवृत्तिः कार्या यज्ञादिभिः ऐहलौकिकं धनं त्याज्यं देवतानां प्रीतिः सम्पादनीया आहुतयः देयाः सोऽपि यज्ञः निर्मत्सरतया वेदविहितः इति ज्ञानेन कर्तव्यः। तथा यज्ञे अनुष्ठिते उचिते काले विरागादिभिः ब्रह्मज्ञानेच्छा भवति तदनु यत्नवतः ब्रह्मज्ञानप्राप्तिः तेन सह सागरात् उत्तार्य ब्रह्मपदं प्राप्नोति। यत्पूर्णानन्दैकबोधस्तद् ब्रह्माहमस्मि इति कृतकृत्यो भवति। तदेव फलं यस्तु अनर्थज्ञः तस्य ईदृशं फलं ईदृशफलदः वेदः नास्ति वेदस्तु एकः एव अस्ति किन्तु यः अर्थज्ञः तस्मै ईदृशं फलं प्रयच्छति यः अनर्थज्ञः तं प्रति अयं वेदः अधेनुर्भवति अधेन्वा वेदेन मायया चरति अनर्थज्ञः। पाठमात्रं प्रति वेदरूपा वाक् धर्मज्ञानरूपं क्षीरं न दोत्थि इति अधेनुः। क्षीरं नाम किं धर्मज्ञानरूपं कर्मकाण्डानां धर्मपरं धर्मः फलं ब्रह्मकाण्डगतमन्त्राणां ज्ञानं ब्रह्मज्ञानं फलं धर्मज्ञानरूपं फलं न दोग्धि इत्यतः अधेनुः। अत एव असौ माया कपटरूपा ऐन्द्रजालिकनिर्मितगोसदृशरूपत्वात् तया मायया सह चरणयं पुरुषार्थं न लभते। इत्थं यास्केन ज्ञानस्तुति अज्ञाननिन्दोदाहरणस्य प्रपञ्चितत्वात् यच्च स्तूयते तद्विधीयते इति न्यायेन अध्ययनवत् अर्थस्यापि विधिः अभ्युपगन्तव्यः। यच्च स्तूयते तदवश्यं विधीयते इत्यनेन अध्ययनविधेः यथा अध्ययनं यथा बुध्यते एवं स्तूयमानस्य अर्थज्ञानस्य विधानमपि अस्ति तत् विधायकं वाक्यान्तरं द्रष्टव्यं तेनैव विधिना इति न इति न्यायेन अध्ययनवत् अर्थस्यापि विधिः किन्तु विध्यन्तरेण सिद्धिः इति आरब्धं तत्र। उत्तरीत्या अध्ययनस्य अक्षरग्रहणादुक्ते अर्थज्ञानम् अविहितं स्यात् इत्युक्ते कथम् अविहितं कथं स्तूयते अर्थज्ञानम् इत्यतः अवश्यं तद् विहितमेव अवगन्तव्यम् इति। किञ्च नक्षत्रेष्टिकाण्डे प्रतिष्ठिफलवाक्यं याग तद्वेदनयोः समानमेव आम्नायते। यथा हवा अग्निर्देवा देवानाम् अन्नादः एवं हवा एष मनुष्याणां भवति य एतेन हविषा यजते यौ चैनमेवं वेद। प्रतिष्ठि फलवाक्यं यागस्यापि तत्फलं तद्वेदनस्यापि ज्ञानस्यापि तत्फलं
इति आम्नायते। अतः यागवत् फलाय स्ववेदनमपि विधीयते। अनुष्ठानार्थं मन्त्राः इत्यर्हि नक्षत्रेष्टिकाण्डे पठितानां मन्त्राणाम् अर्थज्ञानेन तद् अनुष्ठानेन यत् फलं तादृशं फलम् अर्थज्ञानेनापि भूतिमर्हति। त्यागवत् फलाय स्ववेदनमपि विधीयते। अनेन न्यायेन सर्वेषु ब्राह्मणेषु वेदनविधयः द्रष्टव्याः। य एवं वेद इति बहुवारं वारं वारं तत्र तत्र वेदनमपि विधीयते एव। ननु विद्याप्रशंसा इति सूत्रे वेदनफलानां प्रशंसारूपत्वं जैमिनिना सूचितम्। नाम यथा अर्थवादानां स्तुतिमात्रपरता एवं वेदनस्य यत् फलम् इत्युक्तं तद् वस्तुतः वेदनस्य फलं नास्ति। वेदनस्य प्रशंसार्थं विद्यायाः प्रशंसा वेदनफलम् इति जैमिनिना सूचितं। तर्हि वस्तुतः तत् फलं नास्ति इति आगच्छति खलु। इति चेत् तथा नास्ति को जैमिनिना सूत्रितं विद्या प्रशंसा इति विद्यमानेनापि फलेन प्रशंसितुं शक्यत्वात् अविद्यमानं फलमादाय प्रशंसा कर्तनीया इति नास्ति खलु। विद्यमानमेव उच्यते चेत् भो शीर्षं फलमस्ति इति प्रतिपादनमपि प्रशंसैव भविष्यति। अविद्यमानेनैव प्रशंसा कर्तव्या इति तु नास्ति। विद्यमानमादाय अपि कर्तुं शक्यते खलु। अतः वेदनस्य यत् फलं वास्तविकं तादृशं फलमादाय एव प्रशंसा कृता। सा प्रशंसार्था इति अवगन्तव्यम् इति महर्षेः तात्पर्यम्। दर्शयागस्य पूर्णमासयागस्य च अतिपादे सति प्रायश्चित्तरूपां वैश्वानरेष्टिं विधातुं विद्यमानेनैव स्वर्गफलेन स्तुतिः क्रियते। स्वर्गाय हि लोकाय स्वर्गाय हि लोकाय दर्शपूर्णमासा विद्येते ये। नाम दर्शपूर्णमासयोः फलं स्वर्गरूपं फलं। तत्र अधिपादेशे वैश्वानरेष्टिः फलं। वैश्वानरेष्टिः कर्तव्या इति उच्यते। अधिपादेशे प्रायश्चित्तरूपां वैश्वानरेष्टिं विधातुम्। एवं वैश्वानरेष्ट्या किं भवति चेत् स्वर्गरूपं फलं लभ्यते। स्वर्गरूपं फलं तु दर्शपूर्णमासयोरेव फलं खलु इति चेत् विद्यमानमेव फलम् अत्रापि उच्यते। विद्यमानेनैव स्वर्गफलेन स्तुतिः क्रियते। स्वर्गा हि लोकाय दर्शपूर्णमासा विद्येते। एतच्च आचार्यैः ब्रह्मज्ञानफल एवञ्च आचार्यैः ब्रह्मज्ञानफलवाक्यस्यापि स्वार्थे तात्पर्यं दर्शयितुम् उदाहृतम्। इच्छाम्येवार्थवादत्वं वचसः अन्यपरत्वतः यथा वस्तुविधायित्वात् न स्वभूत न त्वभूतार्थवादता उच्येते स्वर्गलोकाय दर्शौ यथा यथा न त्वभूतार्थवादत्वं पापश्लोका शुद्रियथा। वचसः अन्यपरत्वतः अर्थवादत्वम् इच्छाम्येव। किन्तु अर्थवादत्वमित्येतावता भूतार्थवादता अपेक्षते। अविद्यमानस्य कथनमेव इति न तात्पर्यम्। यथा वस्तुविधायित्वात् न त्वभूतार्थवादता। यथा वस्तुविधायित्वात् न त्वभूत अर्थवादः एव न एतावतापि अविद्यमानार्थवादिकत्वं नास्ति। यथा वस्तुविधायित्वात् न त्वभूतार्थवादता। अभूतः यः अर्थः तस्य तादृशस्य वादः नास्ति। विज्येते स्वर्गलोकाय दर्शादर्शौ यथा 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 तथा। स्वर्गलोकाय दर्शः अदर्शश्च यथा स्वर्गलोकाय युज्यते तत्र वैश्वानरेष्टेः अपि इदमेव फलं। स्वर्गलोकप्राप्तिरेव फलं। तत्र अविद्यमानं फलं उच्यते विद्यमानमेव फलम् उच्यते इतिवत् न त्वभूतार्थवादत्वं पापश्लोका श्रुतिर्यथा।
अभूतार्थवादत्वं नोच्यते। अतः विद्यमानमेव फलं प्रतिपाद्यते तत्र तत्र मन्त्रैः। अतः वेदनप्रशंसायाः अर्थवादत्वे सत्यपि तत् फलं वस्तुतः असत् इति नास्ति, विद्यमानमेव फलम् अर्थवादरूपेण उच्यते। अतः वेदार्थाध्ययनवत् वेदाध्ययनवत् वेदार्थज्ञानमपि सर्वैः अवश्यं सम्पादनीयम्। तादृश अध्ययन विधायकानि वाक्यानि बहूनि श्रुतिरूपाणि सन्ति। तासु स्थालीपुलाकान्यायेन काश्चन ऋचः अद्य दृष्टाः भाष्यानुसारम्। ततश्च अग्रे अतः विषय प्रयोजन संबंध अधिकार्याख्य अनुबंध चतुष्टयं प्रति वयं समागताः स्मः। यत्र आदौ सर्वदा ग्रन्थस्य आदौ येषां चतुर्णां ज्ञानम् अस्माकम् अपेक्षितमित्युच्यते तत्र वेदार्थो विव्रियते। अत्र वेदः विव्रियते, वेदार्थः प्रतिपाद्यते। प्रतिपाद्यमानस्य वेदार्थस्य ज्ञातव्यता अस्ति न वा इति बोधनार्थं वेदादारभ्य वेदस्य प्रामाण्यं, वेदस्य द्वैविध्यं, तत्र मन्त्रलक्षणं, मन्त्रप्रामाण्यं, ब्राह्मणप्रामाण्यं, मन्त्रलक्षणं तदनन्तरं तादृशस्य अध्येयत्वम् इत्यादिकं सुदृढं व्याख्याय न त्वध्ययनमात्रेण इष्टसिद्धिः अधीतस्य वेदस्य अर्थज्ञानमपि अवश्य कर्तव्यम्, अवश्य ज्ञेयम् इति प्रतिपाद्य व्याख्येयस्य विषयस्य नाम व्याख्या यद् भाष्यं क्रियते तस्य भाष्यस्य विषय साधनार्थम् एतावन्तं विचारम् अकार्षीत् भाष्यकारः सायणाचार्यः। तत्र इतोपि विविच्य अनुबन्धचतुष्टयस्य दर्शनं वयम् अग्रे श्वः कुर्मः। अद्य एतावता चिन्तनम् उपसंहरामः। नत्वा यस्य निश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थ महेश्वर। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।